यन्त्रिकापद्धतिः षड्विंशी उदग्रयन्त्रिकां वन्दे पादुकां यन्निवेशनात् उपर्यपि पदं विष्णोः प्रत्यादिष्टप्रसाधनम् उदग्रयन्त्रिकां वन्दे पादुकां यन्निवेशनात् उपर्यपि पदं विष्णोः प्रत्यादिष्टप्रसाधनम् प्रसभं प्रतिरुद्य कण्टकादीन् भवती शौरिपदाम्बुजादधस्तात् चरणावनिधारयत्यमुष्मिन् उचितच्छायमुपर्यपि प्रतीकम् मुरभिन्मणिपादुके त्वदीया अनघामङ्गुलियन्त्रिकामवैमि स्वयमुन्नमितां प्रदेशिनीं ते परमं दैवतमेकमित्रिचन्तीं स्वदते मणिपादुके त्वदीया पदशाखायुगयन्त्रिका विचित्रा परमं पुरुषं प्रकाशयन्ती प्रणवस्येव परेयमर्धमात्रा अनुयातमनोरथा मुरारेः भवती केळिरथश्रियं दधाति चरणावनियन्त्रिका तवैषा तनुते कूबरसम्पदं पुरस्तात् शङ्के भवत्याः सुभगं प्रतीकं रङ्गेशपादाङ्गुलिसङ्ग्रहार्थं त्राणाय पादावनिविष्टपानाम् आज्ञाकरीमङ्गुलिमुद्रिकां ते अलङ्कृतं कर्णिकयोपरिष्टात् उदग्रनाळं तव यन्त्रिकांशं पद्मापतेः पादसरोजलक्ष्म्याः प्रत्येमि पादावनिकेळिपद्मम् उपरि विनिहितस्य केशवाङ्ग्रेः उपरि पदावनियन्त्रिकात्मिकात्वम् इति तव महिमा लघूकरोति प्रणतसुरेश्वरशेखराधिरोहं नित्यं पदावनिनिबद्धकिरीटशोभं पद्मालया परिचितं पदमुद्वहन्त्याः अङ्गीकरोति रुचिमङ्गुलियन्त्रिका ते साम्राज्यसम्पदनुरूपमिवातपत्रम् प्रथमा कलेव भवती चरणावनिभाति रङ्गचन्द्रमसः शृङ्गोन्नतिरिव यत्र श्रियं विभावयति यन्त्रिका योगः प्रथमा कलेव भवती चरणावनिभाति रङ्गचन्द्रमसः शृङ्गोन्नतिरिव यत्र श्रियं विभावयति यन्त्रिका योगः इति श्रीपादुकासहस्रे यन्त्रिकापद्धतिः षड्विंशी।